कनकदारस्तोत्र अङ्गं हरिपुलकभूषणमाश्रयन्ती भृङ्गाङ्गने मुकुलाभरणं तमादम् अङ्गीकृतकिलविभूतिरपाङ्गलीला माङ्गल्यतास्तु मम मङ्गलदेवताय मुग्धा मो विदति वदने मुरारे प्रेमत्रापा प्रणिहितानि गतागतानि मालद्रष्टोर्मधुकरीव मोहोत्पलय सा मे श्रियं दिशतु सागरसम्भवायः आ मीलिताक्षमधिगम्यमुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरसितकनिनीकपक्षं नेत्रम् भूते भुवन्नेम भुजङ्गशयङ्गनाय बाहन् त्वरे मधुदितसितकौस्तुभया हारावलिचहरी नीलमणि विवाति कामभ्रदभग भवतो विकटाक्षमाला कल्याणमवतु मे कमलाललाय कालाम्बुदलिलालीले तोरसिकैटभारे दारादर स्फुरति या तडिदङ्गनी वा मातुः समस्तजगतां मनीय भद्राणि भेदिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमत खलु यत्र भावत् माङ्गल्यवादि मधुमातिनीमन्मतेन मय्या पतेतदियमन्दरमीक्षणां मन्दालसाक्षि मकराकरकन्यकाय विश्वामरेन्द्रपदवीभ्रमदानदक्षः मानन्दहेतुरधिकं मधुविदिषोऽपि ईशन्निधतु मयि क्षणमिक्षणाद्रमिन्दिवरोदर सहोदरमिन्दिराय इष्टाविशिशमतयोऽपि न राययार्द्र जष्टा श्रीपष्टपपदं सुलभं लभन्ते दष्टिप्रहष्टकमलोदरा दीप्तिरीष्टां पुष्टिं कृपिष्ट मम पुष्करा विष्टराय दय्यातलार्यानुपवनो द्रविणाम्बुदारमस्मिन्न किञ्चिन विहङ्गशिशौविशन्नि दुष्कर्म दुष्कर्मघर्ममपन्यचिराय दुर नारायणप्रणयनि नयनाम्बुवः गीर्तेऽवतेति गरुडध्वजसुन्दरीति शाकाम्बरीतिशिशेखरवल्लभेति सृष्टिति प्रलयकेलिषु संस्थितायै तत्स्ये नमस्त्रीभुवनैकगुरोस्तरुणी ಶುತೆ ನಮಸ್ತು ಸರ್ವಸ್ತು ಶುಭಕರ್ಮ ಪ್ರಸುತಿಯೈ ರೇ ನಮಸ್ತು ರಮಣೀಯ ಗುಣಾಶಯ ಶಕ್ೇ ನಮಸ್ತು ಶತಿಪತ್ರ ಕೈತನಾಮಸ್ತು ಪುರುಷೋತ್ತಮವಲ್ಲಾಯ ನಮೋಸ್ತು ನಲೀಕನಿಬಾನಾಯ ನಮೋಸ್ತು ದಿಗ್ಗೋದಿ ಜನ್ಮಭೂಮಿ నమోస్ సోమామృతసోదరాయ నమోస్ నారాయణ వల్లభాయి నమోస్ హేమాభుజ పీఠికాయ నమోస్తు భూమండల నాయకాయ నమోస్ దేవాదిదయాపరాయ నమోస్ శాంగుధ వల్లభాయ నమోస్ దేవీయే భృునంద नमोस्तु विष्णोरुरसि स्थिताये नमोस्तु लक्ष्मीये कमलाललाय नमोस्तु दामोदरवल्लभाय नमोस्तु कान्तै कमलेक्षणाये नमोस्तु भूतै भुवनप्रसूतै नमोऽस्तु देवादिविरार्जितायै नमोऽस्तु नन्दात्मजवल्लभाय सम्पत्कारणी सकल सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राजदानविभवानि सरोरूवाणि त्वद्वन्दनानि दुर्विचारणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षासमुपासनाविधि सकलार्थसम्पदः सन्तानोति वचनाङ्गमानसये स्वां मुरारी हृदयेश्वरी भजे सरसि जनयनी सरोजहस्ते धवलता मां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यं चारु जलाप्लुताङ्गी प्रार्थनामि जगतं जननि मम शेष लोकाधिनाथगृहिणी माम्रताब्धिपुत्रीं कमले कमलाक्षवल्लवे त्वं कमले कमलाक्षवल्लवेतं करुणापूरतरङ्गैतरपाङ्गै अवलोकया माम किञ्चनानं प्रथमं पात्रं दयाय स्तुवन्तु ये स्तुरबिबिरनिर त्ववन्ति ये स्तुतिबिरमीबिरह्नं त्रयीमयीं त्रिभुवनमातारं रमां गुणादिकगुरुतरभाग्यवाजिनो भवन्ति ते भुवि बुध वाविताशाय इति श्रीजगद्गुरु आदिशङ्कराचार्यविरचिता कनकातार स्तोत्रासं स्तोत्रं सम्पूर्णम्